सर्वत्र गोविंद नाम संकीर्तनम गोविंद गोविंद दशकम 99 वेद स्तुति श्लोकास 1-5 विष्णोर वीर्याणि कोवा विष्णोर वीर्याणि कोवा विष्णोर वीर्याणि कोवा कथयतु धरणे हे कथयतु धरणे हे कथयतु धरणे कश्चरेणोन्मिमीते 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 यस्यैवाङ्घ्रित्रयेण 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 त्रिजगदभिमितम् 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 मोदते पूर्णसम्पत् मोदते पूर्णसम्पत् मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते योऽसौ विश्वानि धत्ते योऽसौ विश्वानि धत्ते प्रियमिह परमं प्रियमिह परमं प्रियमिह परमं धाम तस्याभियायां धाम तस्याभियायां धाम तस्याभियायां तद्भक्ता यत्र माद्यन्ति तद्भक्ता यत्र माद्यन्ति तद्भक्ता यत्र माद्यन्ति अमृतरसमरन्दस्य यत्र प्रवाहः अमृतरसमरन्दस्य यत्र प्रवाहः अमृतरसमरन्दस्य यत्र प्रवाहः विष्णोर्वीर्याणि को वा कथयतु धरणे कश्चरेणोन्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि दत्ते प्रियमिह परमं धाम तस्याभियायां तद्भक्ता यत्र माद्यन्ति अमृतरसमरन्दस्य यत्र प्रवाहः आद्यायाशेषकर्त्रे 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 प्रतिनिमिषनवीनाय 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 भर्त्रे विभूतेः भर्त्रे विभूतेः भर्त्रे विभूतेः भक्तात्मा विष्णवेयः भक्तात्मा विष्णवेयः भक्तात्मा विष्णवेयः प्रदिशति अविरादीनि प्रदिशति अविरादीनि प्रदिशति अविरादीनि यज्ञार्चनादौ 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 कृष्णाद्यं जन्मयो वा कृष्णाद्यं जन्मयो वा कृष्णाद्यं जन्मयो वा महदिह महतो महदिह महतो महदिह महतो वर्णयेत् सोऽयमेव वर्णयेत् सोऽयमेव
वर्णयेत् सोऽयमेव प्रीतपूर्णो यशोभिः प्रीतपूर्णो यशोभिः प्रीतपूर्णो यशोभिः त्वरितमभिषरेत् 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 प्राप्यमन्ते पदं ते प्राप्यमन्ते पदं ते प्राप्यमन्ते पदं ते आध्यायाशेषकर्त्रे प्रतिनिमिष नवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवेयः प्रदिशति अविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्मयो वा महतिह महतो वर्णये सोऽयमेव प्रीतपूर्णो यशोभिः त्वरितमभिसरे प्राप्यमन्ते पदं ते हे स्तोतारकवीन्द्राः हे स्तोतारकवीन्द्राः हे स्तोतारकवीन्द्राः तमिह खलु यथा तमिह खलु यथा तमिह खलु यथा चेतयद्वे तथैव चेतयद्वे तथैव चेतयद्वे तथैव व्यक्तं वेदस्य सारम् व्यक्तं वेदस्य सारम् व्यक्तं वेदस्य सारम् प्रणुवत जननोपात प्रणुवत जननोपात प्रणुवत जननोपात लीला कथाभिः लीला कथाभिः लीला कथाभिः जानन्तश्चास्य नामानि जानन्तश्चास्य नामानि जानन्दश्चास्य नामानि अखिलसुखकराणीति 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 सङ्कीर्तयध्वं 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 हे विष्णो कीर्तनाद्यैः हे विष्णो कीर्तनाद्यैः हे विष्णो कीर्तनाद्यैः तव खलु महतः तव खलु महतः तव खलु महतः तत्त्वबोधं भजेयम् तत्त्वबोधं भजेयम् तत्त्वबोधं भजेयम् हे स्तोतारकवीन्द्राः तमिह खलु यथा चेतयद्वे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपात लीला कथाभिः जानन्तश्चास्य नामानि अखिल सुखकराणीति सङ्कीर्तयध्वं हे विष्णो कीर्तनाद्यैः तव खलु महतः तत्त्वबोधं भजेयम् विष्णो कर्माणि विष्णो कर्माणि विष्णो कर्माणि सम्पश्यत मनसि सदा सम्पश्यत मनसि सदा सम्पश्यत मनसि सदा यैस धर्मान बध्नात् यैस धर्मान बध्नात् यैस धर्मान बध्नात् यानीन्द्रस्यैष भृत्यः
यानीन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोक्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशम् यस्य सम्यक् प्रकाशम् विप्रेन्द्रा जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते विष्णो कर्माणि संपश्यत मनसि सदा यैष धर्मान् वदनात् यानीन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोक्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशम् यस्य सम्यक् प्रकाशम् विप्रेन्द्रा जागरूकाः कृतबहुनुतयो यश्च निर्भासयन्ते। नो जातो जायमानोऽपि च समधिगतः त्वन्महिम्नोऽवसानम् देवश्रेयांसि विद्वान् प्रतिमुहुरपिते नाम शंसामि विष्णो तं त्वां संस्तौमि नानाविदनुतिवचनैः अस्य लोकत्रयस्याप्यूर्ध्वम् विव्राजमाने विरचितवसतिम् तत्र वैकुण्ठलोके नो जातो जायमानोऽपि च समधिगतः त्वन्महिम्नोऽवसानम्
देवसेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णु तं तां संस्तौमि नानाविधनुतिवचनैः अस्य लोकत्रयस्यापि ऊर्ध्वं विव्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके सर्वत्र गोविंद नाम संकीर्तनम् गोविंद गोविंद लाइक शेयर एंड सब्सक्राइब टू आन्मीक सारन।